श्रीमहासुदर्शनस्तोत्रम्। अम्बरीष उवाच त्वमग्निर्भगवान् सूर्यः त्वं सोमो ज्योतिषां पतिः त्वमापस्त्वं क्षितिर्व्योम वायुर्मात्रेन्द्रियाणि च। सुदर्शन नमस्तुभ्यं सहस्राराच्युतप्रिय सर्वास्त्रघातिन् विप्राय स्वस्ति भूया इडस्पते। त्वं धर्मस्त्वमृतं सत्यं त्वं यज्ञोऽखिलयज्ञभुक् त्वं लोकपालः सर्वात्मा त्वं तेजः पौरुषं परम्। नमः सुनाभाखिलधर्मसेतवे ह्यधर्मशीलासुरधूमकेतवे त्रैलोक्यगोपाय विशुद्धवर्चसे मनोजवायाद्भुतकर्मणे गृणे। त्वत्तेजसा धर्ममयेन संहृतम् तमः प्रकाशश्च धृतो महात्मनाम् दुरत्ययस्ते महिमा गिरां पते त्वद्रूपमेतत् सदसत्परावरम्। यदा विसृष्टस्त्वमनञ्जनेन वै बलं प्रविष्टो जितदैत्यदानवम् बाहूदरोर्वङ्घ्रिशिरोधराणि वृक्णन्नजस्रं प्रधने विराजसे। सत्त्वं जगत्त्राणखलप्रहाणये निरूपितः सर्वसहो गदाभृता विप्रस्य चास्मत्कुलदैव हेतवे विधेहि भद्रं तदनुग्रहो हि नः। यद्यस्ति दत्तमिष्टं वा स्वधर्मो वा स्वनुष्ठितः कुलन्नो विप्रदैवं चेत् द्विजो भवतु विज्वरः। यदि नो भगवान् प्रीतः एकः सर्वगुणाश्रयः सर्वभूतात्मभावेन द्विजो भवतु विज्वरः। श्रीशुक उवाच इति संस्तुवतो राज्ञः विष्णुचक्रं सुदर्शनम् अशाम्यत् सर्वतो विप्रम् प्रदहत् राजयाज्ञया। समुक्तोऽस्त्राग्नितापेन दुर्वासा स्वस्ति मांस्ततः प्रशशंस तमुर्वीशम् युञ्जानः परमाशिषः।